दृष्ट्वा हर्षाश्रुक्षालितस्तनी अनुग्राह्यास्मि देवेश हरे सर्वाधिकारण अकण्टकश्रियम् देहि मत्सुतानाम् दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातम् किमस्तीह किम् माम् मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतान्नहम् तुमिच्छामि मत्सुतादीति जायतः तान हत्वा श्रियम् देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीम् कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि